अश्वपूर्वाम् रथमध्याम् हस्तिना आदप्रबोधिनीम् श्रियं देवीमुपह्वयेष्टिर्मा आ देवीर्जुषताम् काम सोऽस्मिताम् हिरण्यप्राकाराम् आर्द्राम् ज्वलन्तीम् तृप्तान् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसां वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वां vrNe आदित्यवर्णे तपसो धीजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फला आनि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतमां दे एव सखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षिप्पिपासामलां ज्येष्ठामलक्ष्मीं नाश्रयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्री शिरतान्यशा कर्दमेन प्रजा भूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्कीदव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा आद्रां ह्यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहा महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो श्वान निन्देयं पुरुषाणां महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।